राधे राधे। यह शनि देव का अद्भुत एवं महाशक्तिशाली स्तोत्र, दशरथ जी ने इस स्तोत्र के द्वारा शनि देव की स्तुति की थी। जो साधक शनि देव के कष्ट से पीड़ित है, शनि देव जन्य पीड़ा से पीड़ित है, या ढैया साढ़े साथी दशा महाअंतर दशा या पित्यंतर दशा जन्य कष्ट से पीड़ित है, उन साधकों को इस स्तोत्र का नित्य पाठ करना चाहिए। अथ दशरथ कृत शनैश्चर स्तोत्रम विनियोगः। ओम अस्य श्री शनैश्चर स्तोत्र मंत्रस्य दशरथ ऋषि शनैश्चरो देवता त्रिष्टुप छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीणां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रो वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि शेषाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीडातिमन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुना तटे च सरस्वती पुण्यजले ग्रहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस् तस्मै नमः श्रीरविनन्दनाय। अन्य प्रदेशात् स्वगृहं प्रविष्टस् त्वदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभुर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारीर्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते।
इति श्री दशरथ कृतम शनैश्चर स्तोत्रम संपूर्णम। अथ दशरथ कृत शनैश्चर स्तोत्रम विनियोगः। ओम अस्य श्री शनैश्चर स्तोत्र मंत्रस्य दशरथ ऋषि शनैश्चरो देवता त्रिष्टुप छंदः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथव ब्रूः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीणां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रागेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रो वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि शेषाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीडातिमन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले ग्रहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस् तस्मै नमः श्रीरविनन्दनाय। अन्य प्रदेशात् स्वगृहं प्रविष्टस् त्वदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। द्रष्टा स्वयंभुर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारीर्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। इति श्री दशरथकृतं शनैश्चर स्तोत्रं सम्पूर्णम्। अथ दशरथ कृत शनैश्चर स्तोत्रम् विनियोगः। ओम अस्य श्री शनैश्चर स्तोत्र मंत्रस्य
दशरथ ऋषि शनैश्चरो देवता त्रिष्टुप छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथव ब्रूः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीणां तस्मै नमः श्रीरविनन्दनाय। सुराः किं पुरुषो रगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रो वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि शेषाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीडातिमन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वतीपुण्यजले ग्रहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस् त्वदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभुर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारीर्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठे तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। इति श्रीदशरथकृतं शनैश्चर स्तोत्रं सम्पूर्णम्। अथ दशरथ कृत शनैश्चर स्तोत्रम् विनियोगः। ओम अस्य श्री शनैश्चर स्तोत्र मंत्रस्य दशरथ ऋषि शनैश्चरो देवता त्रिष्टुप छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथव ब्रूः
कृष्ण शनि पिंगल मंद सौरी नित्यं स्मृतो यो हरते च पीणां तस्मै नमः श्री रविनन्दनाय सुरासुराः किं पुरुषो रागेन्द्र गंधर्व विद्याधर पन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्रो वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानि शेषाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीडातिमन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वतीपुण्यजले ग्रहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस् त्वदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय द्रष्टा स्वयंभुर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारी यग्जुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय सन्न्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते इति श्रीदशरथकृतं शनैश्चरस्तोत्रं सम्पूर्णम् अथ दशरथकृतशनैश्चरस्तोत्रं विनियोगः ॐ अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीणां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं
पुरुषो रागेन्द्र गंधर्व विद्याधर पन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्रो वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानि शेषाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीडातिमन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले ग्रहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस् तस्मै नमः श्रीरविनन्दनाय अन्य प्रदेशात् स्वगृहं प्रविष्टस् त्वदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय द्रष्टा स्वयंभुर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारी यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय सन्न्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते इति श्रीदशरथकृतं शनैश्चरस्तोत्रं सम्पूर्णम् अथ दशरथकृतशनैश्चरस्तोत्रं विनियोगः ॐ अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः सनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीणाम् तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो रागेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय
नरा नरेन्द्राः पशवो मृगेन्द्रो वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानि शेषाः पुरपातनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीडातिमन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले ग्रहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस् तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस् त्वदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय द्रष्टा स्वयंभुर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारी यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय सन्न्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते इति श्रीदशरथकृतं शनैश्चरस्तोत्रं सम्पूर्णम् अथ दशरथकृत शनैश्चर स्तोत्रम् विनियोगः ओम अस्य श्री शनैश्चर स्तोत्र मंत्रस्य दशरथ ऋषि शनैश्चरो देवता त्रिष्टुप छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः सनिपिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीणाम् तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो रगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्रो वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन
तस्मै नमः श्री रविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानि शेषाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीडातिमन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले ग्रहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस् त्वदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय द्रष्टा स्वयंभुर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारी यग्जुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय सन्न्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते इति श्रीदशरथकृतं शनैश्चर स्तोत्रं सम्पूर्णम्।